नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाघवे सेनान्ये दिशाञ्चपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः तस्मिन्धराय देवदेवधीनाम् पतये नमो नमः बभ्रुषाय विन्ध्यासिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने भक्तानाम् पतये नमो नमः भवस्य हेत्यै जगताम् पतये नमो नमः रुद्राय तथा क्षेत्राणाम् पतये नमो नमः सूताय हन्याय वनानाम् पतये नमो नमो